संकर्षणाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः। अधो दिशन्तु भूतपिशाच एते भूतिकारकाः एतेषां ब्रह्मकर्मे परमात्मा देवता देवी गायत्री नन्दः प्राणायामे गोदावर्योः मध्यदेशे समस्त देवता ब्राह्मण हरिहर संविदौ अस्मिन् वर्धमान व्यवहार्य नानाविध गोत्रोद्भवस्य नानाविध नामधेयस्य అందరూ అనండి क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयु आरम्य मोक्ष चतुर्विध पुरुषार्थ फल सिद्धि अर्थम मम जन्मकाल जन्म नक्षत्र जन्म राशि आदि वंद्यादि दशविध वंद्यादि समस्त पितृ नाग दोष निवारी सूर्य नारायण स्वामी कृपा कटाक्ष सिद्धिद्वार संतान भर्ग जन्म पीड़ा परिहार अर्थम संपूर्ण गृह ग्रह दोष निवारण अर्थम श्री सूर्य नारायण स्वामी सहित धनलक्ष्मी समेत धन्वंतरी देवालय मंटपेन मम स्नानं చేసుకోండి తదంగా నిర్విఘ్నేన పరిసమాం చెప్తం కలశ గణపతి పూజాఖ్యం కర్మ కరిష్యే ఈ ముందు నడవడి కార్యంలో పసుపు కుంకుమ గంధము అక్షతలు కోటేశంకర अस्मिन् कलशे वर्णमावाहयामि इन्द्राद्यस्वरूपा देवतामावाहयामि कुलदेवतामावाहयामि इष्टदेवतामावाहयामि तन्मयेन ఇప్పుడు ఈ విధంగా పట్టుకోండి ओम कलमध्यमुखे विष्णुखंडे रुद्रस्तमास्थितः मूले तत्र शिरो ब्रह्ममध्ये मातृमास्पदः पुष्पोभारः सर्वे सप्तभैवाः सुन्दरः ऋग्वेदो यजुर्वेदः अन्वैवेदः सर्वे कलशः पुनमास्थितः आयातदेव पूजयार्थं सर्वविधक्षेकारकः आकलशे सुधावति पवित्रे वर्षिष्यते उक्ते यज्ञे वर्तते आभोगायनं सर्वं विश्वाभूतान्यमः नामावाहमावो नमावो विराधावस्वरा चिंतावश्यापो भवति विषयावत्यमो नर्वा देवता संस्कृति प्रसुनि कवि जीवनावला प्रत्येकस्वार्था गायते नमः ज्योतिष्यच्चरा इमते नन्दयमाते विरुद्धेन ब्रह्महस्तं श्रीमन्महागणपति अनुग्रहदेवतं गणपति पूजाख्यां करिष्ये वरञ्जनं विष्णुवे ओम गणपति कुम्भामहे पवित्रं ईश्वरी नमोदानन्वायो वैश्यं नन्दानयामि कुम्भोयति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् कुम्भमाय देवं समर्पयामि अस्तु